ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्त्यैकान्द्रिसरोजे शशिशकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसच्चोलिकां दस्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिभालाम् अथ सप्तमोऽध्यायः ऋषिरुवाच आज्ञप्तास्ते ततो दैत्या चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः दद्रशुस्ते ततो देवी मीषद्धासां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातु मुद्यमं चक्रुरुद्यताः आकृष्टचापासीधरा स्तत्थान्येतत्समीपगाः ततः कोपं चकारोच्चै रम्बिका तानरीं प्रति कोपेन चास्यावदन मषीवर्णामभूत्तदा भ्रुकुटीकुटिलात्तस्या ललाटफलकादृतम् कालीकरालवदना विनिष्क्रान्ता सिपाशिनी विचित्रखटवाङ्गधरा नरमाला विभूषणा वीपीचर्मपरिधाना शुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वालनभीषणा निमग्ना रक्तनयना नागापूरितदिग्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणा मभक्षयत तद्बलम् पार्ष्णीग्राहां कुशग्राह योधघण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योद्धं तुरगै रथं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यतिभैरवम् एकं जग्राहकेशेषु ग्रीवायामथ चापरम् पादेनाक्रम्य चैवान्य मुरसान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि महाश्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलीनां तद्बलं सर्वम् असुराणां दुरात्मनां ममर्दा भक्षयच्चान्यान्यांश्चाताडयत्तथा असिनानि हताः केचित् केचित् खत्वाङ्गताडिताः
जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वं असुराणां निपातितम् दृष्ट्वा चण्डोऽभिदुद्राव तां कालीमतिभीषणाम् शर्वर्षैर्महाभीमैर्भीमाक्षी तां महासुरः छादयामास चक्रैश्च मुण्डक्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखम् बभूर्यथार्कबिम्बानि सुबाहूनि घनोदरम् ततो जहासातिरुषा भीमं भैरवनादिनी काली करालवक्रान्त दुर्दर्श दशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डं निपातितम् तमप्यपातयद्भूमौ सा खड्गाभिहतं रुषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितम् मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहास विश्रमभ्येत्य चण्डिकां मया तवात्रोपहृतो चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भम् निशुम्भम् च हनिष्यसि ऋषिर्वाच तावानीतौ ततौ दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिका वचः यस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवि भविष्यसि श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सत्या सन्तु श्रीजगदम्बार्पणमस्तु।